स्वात्मा स्थित सर्वगत समस्तव्यापारवेदी विनिवृत्तसङ्ग प्रवृत्तकालोऽप्यजरो हरेण्य पायादपायात् पुरुषः पुराणः परैर्चिन्त्यं युगभा 是。 स्ततो व्यापीडितं बालनिवात्मदोषे रुल्लाघतां लोकमवापि पस्त्वं हिताहितान्वेषणमान्द्यभाज सर्वस्य जन्तोरसि बालवैद्य दाता स्वा नद्यश्वैत्यच्युतदर्शिताश स व्याजमेवं रमयत्यशक्तः क्षमे दत्से दत्सेविमतं नताय उपैति भक्त्या ैव व्यापत्वदीयान्तराणि तवानवस्था परमार्थतत्वं त्वया न पुनरागमश्च दृष्टं विहाय त्वमदृष्टमहिषी विरुद्धवृतोऽपि समञ्जसस्त्वं स्मर सुदग्धो भवतैव तस्मिन् ेतृभावं हितयोर्भवाब्दौ जिनेन्द्रनौ नाविकयोरिवाख्य सुखाय दुःखानि गुणाय दोषान् धर्माय पापानि समाचरन्ति तैनाय बाणासिकता समूहं निपीडयन्ति स्फुटमा विशापहारं मणिमौषधानि मन्त्रं समुद्दिशर स्य पत्युपरिकर्मरम्यं नागम्यरूपस्य तवोपकारीं तस्यैव हेतुः स्वसुखस्य भानो उद्विभ्रतश्चत्रमिमादरेण कोऽपेक्षकस्त्वं क्वसुखोपदेश स वा सर्वजगद्मवे विचिन्ते तुङ्गात्फलं यत्तदकिञ्चनाच्च प्राप्यं समृद्धान्नदनेश्वरादेव निरं श्लोक एकविस्ते चालीस् श्रिया परं पश्यति साधुनिस्व श्रीमान कश्चि कृपणं त्वदन्य यथा प्रकाश स्थित प्रकाशस्थितमन्धकार स्थायिक्षते सौ न तथा तमस्थम तमस्थं स्ववृद्धिनिश्वासनिमेषभाजी प्रत्यक्षमात्मानुभवेऽपि मूढ किं चाखिलज्ञेयविवर्ति बोध स्वरूपमत्यक्षमवैति लोकम् तस्यात्मजस्तस्य पितेति देवं त्वामेव गायन्ति कुलं प्रकाश्य तेद्यापि नन्वा त्यवश्यं पाणौ कृतं हेमपुनस्त्यजन्तीं दत्तस्त्रिलोक्यां विभूता सुरासुरास्तस्य महान् सलाभम् मोहस्य मोहस्त्वैको विरोद्धुं मूलस्य नाशो बलवद्विरोधम् मार्गस्त्वयैको ददृशे विमुक्ते चतुर्गतीनां गहनं परेण सर्वं मया दृष्टमिति स्मयेन त्वं मा कदाचित् भुजमालुलोकः स्वर्वानुरर्कस्य संसारभोगस्य वियोगभावौ विपक्षपूर्वाभ्युदयास्त्वदन्निम् अजानतस्त्वां नमतः फलं यत् तज्जानतोऽन्यं न तु काच धिया तस्य वहतो नरितः प्रशस्तवाचश्चतुराकषायै दग्धस्य व्यवहारमाहु गतस्य दीपस्य तत्त्वं दृष्टं कपालस्य च मङ्गलत्वम् नानार्थमेकार्थमदस्त्वदुक्तम्, हितं वचस्ते निशमय निर्दोषतां केन विभावयन्ति ज्वरेण मुक्तः सुगमः स्वरेण न क्वापि च वाक्ते काले क्वचित् कोऽपि तथा नियोगः न पूरयाम्यं बुदिविद्युदंशो स्वयं हि शीतद्युतिरभ्युपैतिं गुणा गभीरा परमा प्रसन्ना बहुप्रकारा बहवस्तवेतिं दृष्टोयमन्तस्तवनेन तेषां गुणो गुणानां किमतः परोस्ति स्तुत्या परं नाभिमतं हि भक्त्या स्मृत्या प्रणत्या च ततो भजामि स्मरामि देव पुण्यहेतुं नमाम्यहं वन्द्यमवन्दितारम् अशब्दमस्पर्शमरूपगन्धं त्वां नीरसन्तद्विषयावबोधम् सर्वस्य मातारममेयमन्यै जिनेन्द्रमस्मार्यमनुस्मरामि निष्किञ्चनं प्रार्थिमर्थ निष्किञ्चनं प्रार्थितमर्थवद्भि विश्वस्य पारं तमदृष्टपारं पतिं जिनानां शरणं व्रजामि त्रैलोक्यदीक्षा गुरवे नमस्ते यो वर्धमानोऽपि भूत् प्राग्गण्डशैलः पुनरद्रिकल्पः पश्चान्नमेरुकुलपर्वतो भूत् स्वयं प्रकाशस्य दिवा निशावां न बाध्यतायस्य न बाधकत्वं न लाघवं गौरवमेकरूपम् वन्दे विभुङ्कालकलामतीतम् इति स्तुतिं देवविधाय दैन्यात् वरं न याचे त्वमुपेक्षकोऽसि छाया संश्रयतः स्वतः स्यात् कच्छायया त्वय्यैव सक्तां दिशभक्तिबुद्धिं भक्तिबुद्धिम् करिष्यते देव तथा कृपां मे को वात्मपोषे सुमुखो न वितरति विहिता यथा कथञ्चिञ्जिनविनताय मनीषितानि भक्तिः त्वयि नुति विषया पुनर्विशेषान् दिशति सुखानि यशोधनं जयं च इति श्रीधनञ्जयसुरिविरचितं विशापहारस्तोत्रं समाप्तम्